शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओम सरल संस्कृत गीताश्रवणाय सर्वेषां स्वागतम्। इदानीं वयं गीतायाः अष्टादशाध्यायं पठामः। अष्टादशाध्याये सर्वेषां वर्णानां कर्माणि कथं भवन्ति, वर्णानां स्वभावः कथं भवति। वर्णाः इत्युक्ते ब्राह्मणक्षत्रिय वैश्यशूद्राः इति चत्वारः वर्णाः सन्ति खलु। चतुर्णां वर्णानां स्वभावः कीदृशः भवति, ब्राह्मणानां स्वभावः कीदृशः भवति, अन्येषामपि स्वभावः कीदृशः भवति, एवमेव तेषां कर्माणि कथं भवन्ति। कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः इति अत्यन्तं मुख्यं वाक्यं वर्तते। तत्र एकचत्वारिंशत्तमे श्लोके एकचत्वारिंशत्तमे श्लोके कर्माणि प्रविभक्तानि स्वभावप्रभवैः गुणैः इति। स्वभाव इति शब्दस्य अत्र अर्थत्रयं दत्तम् आसीत् शङ्कराचार्यैः। अन्ये व्याख्याकाराः अपि तं तद्भाष्यमेव अनुसृत्य व्याख्यां कृतवन्तः। स्वभावः इत्युक्ते ईश्वरस्य प्रकृतिः त्रिगुणात्मिका माया इति प्रथमः अर्थः। अर्थात् माया प्रभवः अर्थात् कारणं, माया कारणं येषां ते गुणाः इति। अर्थात् सत्वरजस्तमो गुणाः इति। द्वितीयः अर्थः ब्राह्मणस्वभावः एवं भवति। ब्राह्मणस्वभावः कथं भवति, शमः दमः तपः शौचम् इत्यादि ब्राह्मणस्वभावः कस्मिंश्चित् मनुष्ये एते गुणाः भवन्ति चेत् एतत् सत्त्वगुण कारणम्, एतस्य स्वभावस्य कारणं सत्त्वगुणः इति वदामः खलु। एवं ब्राह्मणस्वभावस्य सत्त्वगुणः कारणं भवति। एवमेव क्षत्रियस्वभावस्य रजोगुणः कारणं भवति। एवमेव वैश्यस्वभावस्यापि रजोगुणः एव, परन्तु तम उपसर्जन इत्युक्ते तमोगुणः द्वितीयस्थाने भवति। प्रथमस्थाने रजोगुणः भवति, द्वितीयस्थाने तमोगुणः भवति। एवं भवति चेत् वैश्यः इति। तमोगुणस्य आधिक्यं वर्तते चेत् शूद्रः इति। तमोगुण प्रवर्तनं भवति खलु। तमोगुणप्रवर्तनम् इत्युक्ते निद्रा आलस्य इत्यादि इत्यादि प्रमाद इत्यादि इत्येवं स्वभावः भवति। एवं तेषां स्वभावजं कर्म किं भवति इति वर्णितं। कस्मात् कारणात् कर्माणि विभज्य दातव्यानि खलु, विभज्य वक्तव्यानि खलु। तस्मात् कारणात् स्वभावजं कर्म किं भवति इति वर्णितं। तस्य प्रयोजनं किम् इत्युक्ते वयं मया उक्तमासीत्, यथा इदानीन्तनकाले सैण्टिस्ट् न सैकालजिस्ट् इति वदामः खलु, ते एप्टिट्यूड् टेस्ट् इत्यादिकं निर्वर्त्य अनन्तरं च तेषां स्थानं, त्वम् अस्य स्थानस्य अधिकारी, त्वम् अस्य स्थानस्य अधिकारी इति वदन्ति खलु। एवमेव तस्मिन् काले अस्माकं ऋषीणाम् उद्देशः एवमासीत्। परन्तु अनन्तरकाले यथा कालस्य प्रवाहः जातः, कालप्रवाहे किं जातं, कालप्रवाहे अनेकानि कुलानि उत्पन्नानि। अस्माकं धर्मे केवलं चत्वारः वर्णाः अस्माकं ग्रन्थेषु अस्माभिः प्रप्रथमं ज्ञातव्यः विषयः एवमस्ति। अस्माकं ग्रन्थेषु सर्वत्र चत्वारः वर्णाः एव तत्र उक्ताः, न तु सहस्रशः कुलानि। परन्तु इदानीन्तनाः किं वदन्ति, भवतां किं सनातनधर्मः इत्युक्ते कुलं, सनातनधर्म इस् ईक्वल् टु कास्ट् इति वदन्ति। सनातनधर्मः निर्मूलनीयः इति वदन्ति। कास्ट् अथवा कुलमिति कथम् उत्पन्नम् इत्युक्ते समाजस्य आवश्यकतायाः अनुसारेण एव कुलम् उत्पन्नम् इति वयं तस्मिन् विषये चर्चां कृतवन्तः। एवं सहस्रशः कुलानि मनुना न निर्मितानि, श्रीकृष्णेन न निर्मितानि, न केनापि ऋषिणा निर्मितानि। समाजस्य अवसरात् आवश्यकम् अनुसृत्य एतानि कुलानि उत्पन्नानि। एवं सोशल फिनामिना इति वक्तुं शक्नुमः, अथवा सोशलाजिकल फिनामिना इति वक्तुं शक्नुमः। एवम् अत्र इदानीम् अग्रिमश्लोकाः
अपि किञ्चिदिव जागरूकतया प्रष्टव्याः कस्मात् कारणात् इत्युक्ते स्वे स्वे कर्मण्यभिरतः इति अग्रे अग्रे वक्ष्यति। प्रथमं श्लोकं शृणुमः। श्रीनिवास कृपया श्लोकं पठतु। तथैव आचार्य। स्वे स्वे कर्मण्यभिरतः संसिद्धिं लभते नरः स्वकर्मनिरतः सिद्धिं यथा विन्दति तच्छृणु। स्वे स्वे कर्मणि स्वकर्म इति शब्दः स्वे कर्मणि इति सप्तमी विभक्तिः स्वे स्वे कर्मणि अभिरतः अभिरतः अभिरतिः यस्य अस्ति इति सः अभिरतः इति अभिरति इत्युक्ते अत्यन्तं प्रीतिः अभिरतिः अत्यन्तं प्रीतिः न तु न कश्चित् तत्र किमपि अन्यत् कारणं न भवति अभिरतिः अभिरतः इत्युक्ते मनुष्यः यस्य अभिरतिः वर्तते सः अभिरतः इति संसिद्धिं लभते नरः स्वकर्मनिरतः स्वकर्मनिरतः इति एक एव शब्दः स्वकर्मणि एव निरतः इति स्वकर्मणि एव यस्य रतिः भवति सः स्वकर्मनिरतः निरतः इत्युक्ते नितान्तं रतः इति वा रतिः रतिः यस्य वर्तते इति वा निश्चयेन वर्तते इति वा निरतः स्वकर्मणि एव स्वकर्मानुष्ठाने एव निरतः यः भवति स्वकर्मनिरतः सिद्धिं यथा विन्दति विन्दति इत्युक्ते प्राप्नोति तत् शृणु स्वकर्मणि एव भवान् निरतः भवति चेत् संसिद्धिं भवान् लभते इति अत्र विषयः स्वकर्म इति शब्दस्य अर्थः कः इति अत्र विवादास्पदः विषयः अस्मिन् काले पूर्वस्मिन् काले न आसीत् इदानीन्तनकाले जनाः एते अनेकानि कुलानि उत्पन्नानि खलु ओ मम कुलस्य इदं कर्म मया सर्वदा इदमेव करणीयं वा इति प्रश्नः वर्तते मया उदाहरणतया परिचर्यात्मकं कर्म शूद्रस्य इव स्वभावजमिति उक्तम् अस्माभिः सर्वैरपि सर्वदा सर्वेषु कालेषु सर्वत्र 21st सेञ्चुरी मध्ये अपि परिचर्यात्मकं कर्म एव करणीयं वा वयं पठितुं न योग्य अधिकारिणः वा न वा इति प्रश्नः उदेति अत एव स्वभावजं कर्म इति यत्र विषय स्वभावजं कर्म किम् इति मनसि सर्वदा स्थापनीयः यत् अस्माभिः एकचत्वारिंशत्तमे श्लोके इदानीमेव मया उक्तं कर्माणि प्रविभक्तानि स्वभावप्रभवैः गुणैः स्वभाव इति शब्दस्य अर्थः दत्तः खलु शङ्कराचार्यैः अर्थात् सत्त्वगुणः कस्मिंश्चित् मनुष्ये वर्तते चेत् तं ब्राह्मणमिति निर्दिशतु इति एवमेव रजोगुणः कस्मिंश्चित् वर्तते चेत् सः वैश्यः वा क्षत्रियो वा भवति एवं उद्देशः एवं स्वभाव नियतं कर्म इति शब्द इत्र अत्रापि स्वकर्म इति शब्दस्य एवमेव अर्थः स्वीकरणीयः कस्मात् कारणात् इत्युक्ते शब्दानाम् अर्थाः यत् पुस्तकं वयं पठामः तस्मादेव पुस्तकात् अन्यसन्दर्भेषु अन्यस्थानेषु किमुक्तम् इति अस्माभिः अन्यस्थानेषु श्रीकृष्णेन किमुक्तम् इति दृष्ट्वा एव अर्थः ज्ञातव्यः भवति इदानीन्तनकालस्य अर्थस्य प्रयोजनं नास्ति श्रीकृष्णः कस्मिन् श्रीकृष्णस्य मनसि किमासीत् इति ज्ञात्वा एव अथवा भाष्यकारः किं लिखितवान् तत् ज्ञात्वा एव अर्थः ज्ञातव्यः गीतायां ये शब्दाः तत्र प्रयुक्ताः तेषाम् अर्थाः गीताग्रन्थादेव प्राप्तव्याः इति स्वे स्वे कर्मणि अभिरतः इत्युक्ते अभिरति इति उक्तं खलु मया अभिरतिः सर्वदा रतिः अत्यन्तं प्रीतिः इति अत्यन्तं प्रीतिः शङ्कराचार्याः लिखन्ति तत्परः इति लिखन्ति तत्परः तत्परः इत्युक्ते इदं कर्म मह्यं विहितम् अत एव मया कर्तव्यम् इति प्रीत्या करोति चित्तशुद्धि प्राप्तये चित्तशुद्धिप्राप्तये कर्माणि करोति न तु किमपि अनपेक्ष्य किमपि पुण्यं वा अन्यत् किमपि वा अनपेक्ष्य अत्रापि अस्माभिः कर्मयोगं स्वीकर्तुं शक्नुमः कर्मयोगं वयं स्वीकर्तुं शक्नुमः अत्रापि किं स्वे स्वे कर्मणि अभिरतः अत्यन्तं प्रीत्या करोति न तु मया पुण्यं प्राप्तव्यमिति वा
किमपि अन्यः अन्यत् प्राप्तव्यमिति वा न करोति इति। स्वे स्वे कर्मणि अभिरतः अत्र आनन्दगिरिव्याख्यायां मोक्षापेक्षाम् अन्तरेण इति आनन्दगिरिव्याख्या लिखति। आनन्दगिरिव्याख्यायां वर्तते तत्परः इत्युक्ते तस्मिन्नेव तदेव परम् इति यः मन्यते सः तत्परः खलु। तदेव उत्तमं, तदेव परः, तदेव परम् इति यः मन्यते सः तत्परः इति। अत्र आनन्दगिरिव्याख्यायां मोक्षापेक्षामन्तरेण मोक्षस्यापि अपेक्षा नास्ति। मोक्षापेक्षामपि मनसि मन तत्र किं न स्थापनीयमिति, मोक्षापेक्षा अपि मनसि न स्थापनीया। एवं तत्परः भूत्वा स्वभावसदृशं कर्म करोति इति। एवं करोति चेत् नरः संसिद्धिं लभते। संसिद्धि इति शब्दस्यापि अर्थः कः इत्युक्ते, संसिद्धि इत्युक्ते सामान्यतः अर्थः कः, सिद्धि इति शब्दस्य अर्थः कः, द्वैतसिद्धिः नैष्कर्म्यसिद्धिः इति वदामः खलु। सिद्धिः इत्युक्ते मोक्षप्राप्तिः इत्येव अर्थः। तदेव मनसि निधाय शङ्कराचार्याः लिखन्ति ज्ञाननिष्ठायोग्यतालक्षणा सिद्धिः इति लिखन्ति। साक्षात् स्वकर्मानुष्ठानादेव साक्षात् सिद्धिः न भवति, स्वकर्मानुष्ठानेन एव। उदाहरणतया अहं ब्राह्मणः इति चिन्तयन्तु। ब्राह्मणस्य कर्माणि कानि इत्युक्ते अध्यापनम्, अध्ययनम्, अध्यापनं, यजनं, याजनम्। अहं यजनं याजनं न जानामि, परन्तु किञ्चिदिव यत्किञ्चित् अध्यापनं यत्किञ्चित् कर्तुं शक्नोमि, तदेव अहं कुर्वन्नस्मि। अध्ययनं, भिक्षाटनमपि करणीयं, परन्तु इदानीन्तनकाले भिक्षाटनं न कश्चित् करोति। एवं यावत् शक्ति इदानीन्तनकाले ब्राह्मणाः अपि तेषां वर्णधर्माणाम् अनुष्ठानं वर्णधर्माणाम् अनुष्ठानं कुर्वन्तः सन्ति। एवं संसिद्धि इत्युक्ते स्वकर्मानुष्ठानात्, केवलं स्वकर्मानुष्ठानादेव ज्ञानप्राप्तिः न भवति, तत्र किं मोक्षसिद्धिः न भवति। अत्र ते किं लिखन्ति, ज्ञाननिष्ठा योग्यतालक्षण। स्वकर्मानुष्ठानात् चित्तशुद्धिर्भवति। चित्तशुद्धिः इति चित्तशुद्धिरेव योग्यतां ददाति। किं विद्या ददाति विनयं, विनयाद् याति पात्रतां, पात्रत्वात् धनमाप्नोति इति उक्तरीत्या पात्रता, योग्यता इत्युक्ते पात्रतां ददाति इति। संसिद्धिं लभते नरः ज्ञाननिष्ठा इति उपरि कक्ष्या खलु, तां कक्ष्यां प्राप्तुम् अथवा प्रवेष्टुम् अस्माकं योग्यता भवति इति अर्थः तत्र। एवं स्वकर्मनिरतः, स्वकर्मनिरतः इत्युक्ते स्वकर्मणि एव निरतः, स्वकर्मनिरतः इति, स्वकर्मनिरतः इति समासः खलु। स्वकर्मणि एव निरतः, स्वकर्मणि एव यस्य रतिः भवति सः स्वकर्मनिरतः। तादृशः मनुष्यः सिद्धिं प्राप्नोति। सिद्धिं प्राप्नोति इत्युक्ते ज्ञान, अत्रापि सिद्धि संसिद्धि इति शब्दस्य यः अर्थः दत्तः स एव अर्थः अत्रापि। यथा विन्दति, यथा प्राप्नोति तत् शृणु। अत्र धर्माः इत्युक्ते सर्वेषां मनुष्याणां सामान्यधर्माः केचन भवन्ति। अत्र मधुसूदनसरस्वत्याः व्याख्या विस्तरेण वर्तते, तां व्याख्यामपि वयं द्रष्टुं शक्नुमः। तत्र श्रीमद् महाभारतात् एकः श्लोकः तत्र उदाहृतः। सामान्यधर्माः के भवन्ति इति। सर्वेषां मनुष्याणां धर्माः कथं सामान्यधर्माः भवन्ति खलु। न केवलं ब्राह्मणानां शमदमादीनि उक्तानि, शमदमादीनि तस्य स्वभावः भवति, परन्तु सर्वेषामपि ते अनुष्ठेयानि भवन्ति इति। सामान्यधर्माः कस्मिंश्चित् मनुष्ये स्वभावतः एव शमः, दमः, जिज्ञासा इत्यादि गुणाः तस्मिन् दृश्यन्ते। परन्तु सर्वेषामपि यः कश्चित् तमोगुणवान् भवति, यः कश्चित् रजोगुणवान् भवति, तस्यापि सामान्यधर्माः उक्ताः। तेन अपि शमदमादीनि अभ्यसनीयानि इति अत्र विषयः। यदि सः तमोगुणवान् अपि शमदमादीनाम् अभ्यासं करोति, तस्य तमोगुणः किञ्चिदिव अपगच्छति, शनैश्शनैः रजोगुणे आगच्छति, शनैश्शनैः रजोगुणः अपि न्यूनीभवति, अनन्तरं सत्त्वगुणे आगच्छति इति। सर्वेषां जनानां कृते सामान्यधर्माः इति उक्तानि। सामान्यधर्माः के इत्युक्ते एकः श्लोकः एवं वर्तते, श्लोकद्वयमिति। आनुशंस्यम् अहिंसा च अप्रमादः संविभागिता, श्रद्धकर्मातिथेयं च सत्यमक्रोध एव च।
स्वेषु दारेषु सन्तोषः शौचं नित्यानसूयत आत्मज्ञानं तितिक्षा च धर्मः साधारणो नृप इति। नृप इत्युक्ते धर्मराजं वा कमपि वा उद्दिश्य सन्दर्भः मया न दृष्टः, परन्तु मधुसूदनसरस्वत्याः व्याख्या या वर्तते तस्याः व्याख्यायाः अनुसारेण मयं लिखितवान् अत्र। आनुशंस्यम् इत्युक्ते करुणा, कारुण्यम्। एवमेव अहिंसा च। आनुशंसम् अहिंसा इति शब्दयोः मध्ये लघु भेदः, किञ्चित् भेदः वर्तते। किमित्युक्ते कश्चित् हिंसां न करोति परन्तु कारुण्यमपि न वर्तते इति। करुणा अपि न वर्तते, हिंसां न करोति, एवं भवितुमर्हति खलु मनुष्यः। अत एव आनुशंस्यम् अहिंसा च अहिंसा च अप्रमादः अवधानता, सर्वदा अवधानता वर्तते, अनवधानता न भवति इति। एवं संविभागिता, यत्किञ्चित् तस्य समीपे वर्तते तत् अन्यैः सह विभज्य अन्येभ्यः दत्वा अनुभवति इति। धनं वा भोजनं वा किमपि वा अन्येभ्यः दत्वा अनन्तरं च अनुभवति इति। एवमेव श्राद्धकर्माणि सर्वैः अपि करणीयानि, शूद्रः वा अन्यः वा सर्वैः अपि श्राद्धकर्माणि अस्माकं समाजे वयं पश्यामः। एवम् आतिथेयं च। आतिथेयम् इत्युक्ते अतिथि, अतिथेः किं परिचर्या इति वा उपचारः। अतिथेः उपचाराः इति वदामः खलु। यदा यः कश्चित् अतिथिः आगच्छति चेत् तस्मै तस्य आदरः करणीयः, भोजनादिकं दातव्यम्, आदरः करणीयः खलु। श्रद्धापूर्वकं तस्य आदरः करणीयः। आतिथेयञ्च सत्यं, सत्यं सर्वदा सर्वैः अपि पालनीयमिति। अक्रोध एव च, क्रोधस्यापि न्यूनीकरणम् अपेक्षितम्। स्वेषु दारेषु संयोगः, अन्यदारेषु बुद्धिः मास्तु इति। शौचं, बाह्य अभ्यन्तर शौचं। नित्य अनसूयता, असूया इत्युक्ते गुणेषु दोषाविष्करणम् असूया इति खलु। यः कश्चित् उत्तमः गुणः एव वर्तते परन्तु तं दृष्ट्वा ओ अयं तु निर्घृणः इति वा, अयं भीरुः इति वा, किमपि वा यत्किञ्चित् गुणवान् भवति चेदपि तस्य गुणं न पश्यामः, विगुणमेव तस्य पश्यामः। एवम् अनसूयता, गुणेषु दोषाविष्करणं, दोषमेव पश्यामः। एवमेव आत्मज्ञानं तितिक्षा च। आत्मज्ञानमिति शब्दस्य प्रामुख्यं वर्तते अत्र। सर्वैः अपि आत्मज्ञानं प्राप्तव्यमित्युक्ते सर्वैः अपि सामान्यधर्म आत्मज्ञानं किम् इति। शूद्राः अपि ते तत्र न निराकृताः, आत्मज्ञानात् शूद्राः न निराकृताः इत्यपि अस्माभिः ज्ञातव्यम् एतेषु श्लोकेषु। आत्मज्ञानं तस्मात् कारणात् इत्युक्ते विदुरादयः शूद्राः एव, परन्तु सः आत्मज्ञानी एव। विदुरः वा सूतः वा अन्ये जनाः शूद्राः एव। अस्मिन् वयं कस्मात् कारणात् अहं पुनः पुनः शूद्राणां विषये प्रस्तावं करोमि इत्युक्ते सर्वदा अस्माकं पुरतः सर्वदा एवं प्रश्नाः एव भवन्ति। अस्मान् एते ब्राह्मणाः किं दमनं कृतवन्तः, अस्माकं दमनं कृतवन्तः इत्येवं वर्तते खलु। अभिशंसनं वर्तते ब्राह्मणानाम् उपरि, मुख्यतः ब्राह्मणानाम् उपरि। कस्मात् कारणात् मुख्यतः ब्राह्मणानाम् उपरि इत्युक्ते यदि ब्राह्मणाः समाजे न भवन्ति चेत् अन्ये जनाः सुलभतया प्रवेष्टुं शक्नुवन्ति इति। यदि ब्राह्मणाः न भवन्ति चेत् अन्ये जनाः अत्यन्तं सुलभरीत्या प्रवेष्टुं शक्नुवन्ति। तदेव इदानीं जायमानमस्ति अस्माकं ग्रामेषु, सर्वत्रापि तदेव जायमानमस्ति। ब्राह्मणाः ग्रामेभ्यः निर्गताः, अन्ये जनाः तत्र व्याक्यूम् इति वर्तते खलु, शून्यं कदापि कुत्रचित् न भवति, तत्र प्रविष्टवन्तः अन्ये जनाः। एवम् एतेषाम् उद्देशः एवम्। अत एव अस्माभिः एतादृशाः श्लोकाः जागरूकतया ज्ञातव्याः। मुख्यतः महाभारतम् अस्माभिः सर्वैरपि अवश्यं पठनीयः ग्रन्थः। महाभारतम् अवश्यं पठनीयः ग्रन्थः। मुख्यतया शान्तिपर्वम् पर्वः इति मुख्यतया। अन्यस्थलेषु अपि, बहुषु स्थलेषु अपि धर्मविषये चिन्ता वर्तते। चिन्ता इत्युक्ते चिन्तनं वर्तते, विचारः वर्तते धर्मविषये।
आत्मज्ञानविषये विचारः वर्तते। सर्वैः जनैः अपि आत्मज्ञानम् इति अनुष्ठेयरूपेण, अत्र अनुष्ठेय इत्युक्ते ज्ञातव्य रूपेण अत्र उदाहृतमस्ति। आत्मज्ञानं तितिक्षा च, तितिक्षा अपि सर्वैरपि अभ्यस्तव्या इति। धर्मः साधारणो नृप, धर्माः एते धर्माः अहिंसा सत्यम् अक्रोधः इत्यादीनि सर्वाण्यपि सर्वसाधारणधर्माः इति। विशेषधर्माः इत्युक्ते कः अर्थः? ब्राह्मणानां विशेषधर्माः इत्युक्ते यजनं याजनम् अध्ययनम् अध्यापनं भिक्षाटनम् इत्यादि विशेषधर्माः। यद्यपि वयं न कुर्मः तथापि विशेषधर्माः। एवमेव क्षत्रियाः इदानीं न वर्तन्ते। क्षत्रियाः क्षत्रियाः सर्वे अपि समाजे बहवः जनाः इदानीं वैश्याः एव। बहवः जनाः वैश्याः एव, बहवः जनाः शूद्राः एव। शूद्राः इत्युक्ते परिचर्यात्मकं कर्म। यः कश्चित् MNC मध्ये कार्यं करोति सः किं करोति? MNC मध्ये यः कश्चित् कार्यं करोति सः केवलं परिचर्यात्मकं कर्म किञ्चिदिव भिन्नरूपेण करोति। परिचर्यात्मकं कर्म भिन्नरूपेण करोति। परन्तु अहं शूद्रः इति न मन्तव्यम्। अहं शूद्रः इति न मन्तव्यम्। यदि सः स्वकर्मनिरतः भवति चेत्, स्वकर्मनिरतः इत्युक्ते अध्ययनम् अध्यापनं यत्किञ्चित् करोति चेत्, महाभारतादिकं पठति चेत्, सः परिचर्यात्मकं कर्म करोति चेदपि ज्ञानवान् भवति। एवं ज्ञातव्यम् अस्माभिः। एवं अत्र विषयः। अनन्तरश्लोकं पठतु श्रीनिवास। यतः प्रवृत्तिर्भूतानाम्। तथैव यतः प्रवृत्तिर्भूतानां येन सर्वमिदं ततम् स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः। यतः प्रवृत्तिः भूतानां येन सर्वम् इदं ततं स्वकर्मणा तम् अभ्यर्च्य सिद्धिं विन्दति मानवः। अत्र पूर्वस्मात् श्लोकात् तत्र नूतनः विषयः कः इत्युक्ते, पूर्वस्मिन् श्लोके स्वे स्वे कर्मणि अभिरतः संसिद्धिं लभते इति उक्तवान्। अत्र विषय अत्रापि तदेव भिन्न शब्दैः उक्तमस्ति। स्वधर्माचरणमेव ईश्वराराधनम् इत्यपि। तत्र किं संसिद्धिं लभते इत्युक्ते ज्ञाननिष्ठायोग्यतालक्षणां सिद्धिम् इति तत्र क्लारिफिकेशन् तत्र दत्तमासीत् खलु। तत्र अत्रापि अयमेव अर्थः। स्वधर्माचरणमेव ईश्वराराधनम्। ईश्वराराधनं नाम किम्? वयं तृतीयाध्याये द्वितीयाध्याये वयं दृष्टवन्तः। कर्मयोगः इत्युक्ते कः? ईश्वरार्पणबुद्ध्या कर्माणि करोतु इति। ईश्वरार्पणबुद्ध्या कर्माणि कुर्मः चेत् तदेव किं कर्मयोगः इति। स एव कर्मयोगः इति। ईश्वरार्पणबुद्ध्या इत्युक्ते किम्? अस्माकं परितः यः समाजः वर्तते, समाजः एव ईश्वरः, समाजरूपः ईश्वरः इति। समाजरूपी ईश्वरः इति वा। अर्थात् अत्र यतः प्रथमं शब्दान् पश्यामः। यतः प्रवृत्तिः भूतानां येन सर्वम् इदं ततम् इत्युक्ते व्याप्तं स्वकर्मणा तम् अभ्यर्च्य सिद्धिं विन्दति मानवः। तम् अभ्यर्च्य, सः कः इत्युक्ते अत्र किं कः अर्थः दत्तः? सः इत्युक्ते अत्र ईश्वरः इति लिखितः। अत्र मधुसूदनसरस्वत्याः व्याख्यायां स्पष्टतया यतः इत्युक्ते यस्मात् मायोपाधिकात् चैतन्यात् इति। मधुसूदनसरस्वत्याः व्याख्यां यदि वयं पश्यामः चेत्, यतः प्रवृत्तिर्भूतानां, यतः मायोपाधिकचैतन्य आनन्दघनात् सर्वज्ञात् सर्वशक्तेः ईश्वरात् उपादानात् निमित्तात् च इत्येवं लिखितवन्तः ते। मायोपाधिकं चैतन्यम् ईश्वरः इति वदामः खलु। मायोपाधिकं चैतन्यम् ईश्वरः, अन्तःकरणावच्छिन्नं चैतन्यं जीवः इति वाक्यद्वयं वयं जानीमः। अत्र तदेव लिखितमस्ति। अत्र यतः इत्युक्ते मायोपाधिकं चैतन्यं साक्षात् ब्रह्मकारणं न भवति खलु। ब्रह्म साक्षात् कारणं न भवति। ब्रह्मणि न कश्चित् परिणामः वर्तते। मायोपाधिकं चैतन्यं यद् वर्तते तस्मादेव पञ्चभूतानि वा भूतभौतिक प्रपञ्च उत्पत्तिः भवति खलु। एवं
मायोपाधिक चैतन्य आनन्दघनात् आनन्दघनम् आनन्दघनम् इत्युक्ते आनन्दघनः इति वदामः आनन्दघनः इत्युक्ते तत्र सत्यं ज्ञानम् अनन्तम् अनन्तमेव आनन्दम् इत्यपि वदामः खलु आनन्दघनः इति एवमेव तत्र न कश्चित् तत्र हेयोपादेयवर्जितं यत् वर्तते तदेव आनन्दघनमपि भवति हेय तत्र न किञ्चित् हेयमस्ति न किञ्चित् उपादेयमस्ति इति एवम् आनन्दघनात् सर्वज्ञात् अत्र सर्वज्ञशब्दस्य सर्वशक्तिमान् नियन्त सर्वेषां नियन्ता इति ज्ञातव्यम् ब्रह्मणि ब्रह्मविषये सर्वज्ञः इत्युक्ते सर्वं च तत् ज्ञश्च इति वक्तव्यं ब्रह्मविषये परब्रह्मविषये सर्वं च तत् ज्ञश्च इति सर्वज्ञ शब्दः सर्वज्ञं ब्रह्म इति अत्र सर्वज्ञः ईश्वरः इत्युक्ते पुंलिङ्गशब्दः सर्वज्ञः ईश्वरः इति सर्वज्ञः इत्युक्ते नियन्ता कर्मफलदाता इत्येवं भेदः सर्वशक्तेः ईश्वरात् उपादानात् निमित्तात् उपादानकारणं च निमित्तकारणं च ईश्वरः एव खलु एवं सर्वान्तर्यामिणः इति सर्वान्तर्यामी अपि स एव इति तस्मादेव उत्पत्तिः प्रवृत्तिः इत्युक्ते उत्पत्तिः अथवा चेष्टा वा इति लिखन्ति शङ्कराचार्याः चेष्टा वा चेष्टा इत्युक्ते अस्माकं सर्वेषां सर्वे च सर्वाः चेष्टाः तस्मादेव भवति खलु एवम् एवम् उत्पत्तिः उत्पत्तिर्भूतानां भूतानाम् इत्युक्ते सर्वेषां प्राणिनां न केवलं मनुष्याणां सर्वेषां प्राणिनां येन सर्वमिदं ततं येन ईश्वरेण शङ्कराचार्याः अपि लिखन्ति येन ईश्वरेण शङ्कराचार्याः अपि यतः प्रवृत्तिः यस्मात् अन्तर्यामिणः ईश्वरात् इति ते लिखन्ति भाष्ये येन ईश्वरेण येन इत्युक्ते ईश्वरेण ईश्वरः इत्युक्ते मायावच्छिन्नं चैतन्यं येन सर्वम् इदं ततं ततम् इत्युक्ते व्याप्तं कथं व्याप्तम् अस्माकं सत्तास्फुरणरूपेण तदेव व्याप्तं खलु अस्मात् सर्वेषु प्राणिषु सत्तास्फुरणमिति वदामः सत् चित् इति सत्तास्फुरणम् इत्युक्ते सत् चिति सत् चित् आनन्दः इति त्रयः अपि ब्रह्मणो रूपं केवलं नामरूपे एव जगत् इति तत्र श्लोकः अपि वर्तते खलु कश्चित् श्लोकः वर्तते न स्मरामि झटिति एवं सर्वमिदं व्याप्तं तदेव उपादानं तदेव निमित्तकारणमिति कारणात् सर्वत्र व्याप्तं यथा मृत् मृत् सर्वत्र सर्वेषु घटेषु यथा मृत् वर्तते तथैव सर्वेषु आभरणेषु यथा यथा सुवर्णं वर्तते एवमेव तदेव निमित्तकारणं तदेव उपादानकारणमिति स्वकर्मण स्वधर्माचरणमेव ईश्वराराधनं कस्मात् कारणात् इत्युक्ते विश्वात्मा इति वदामः विश्वात्मा विश्वभावनः इति वदामः विश्वात्मा विश्वमेव आत्मा तस्य विश्व ब्रह्मणि एव इदं सर्वम् अध्यस्तमिति वदामः खलु इतः सर्वं मायाकल्पितमिति मायाकल्पितं जगत् सर्वमपि अध्यस्तमिति वदामः एवम् ईश्वराराधनं परमेश्वरे अस्माकं नित्यकर्माणाम् अर्पणमेव ईश्वरे अस्माकं सर्वेषां कर्मणाम् अर्पणमेव ईश्वराराधनम् इति विषयः खलु एवं स्वकर्मणा तम् अभ्यर्च्य तम् इत्युक्ते अत्र ईश्वरम् अभ्यर्च्य सिद्धिं विन्दति मानवः सिद्धि इत्युक्ते ज्ञान पुनः सेम् ज्ञाननिष्ठायोग्यतालक्षणं लक्षणां सिद्धिम् इति अत्रापि शङ्कराचार्यैः लिखितं वा सिद्धिं अत्रापि लिखितमस्ति ज्ञाननिष्ठायोग्यतालक्षणं सिद्धिं विन्दति मानवः मनुष्यः एवम् इति ते लिखन्ति अभ्यर्च्य पूजयित्वा आराध्य अर्थात् अस्माकं धर्मानुष्ठानम् एव ईश्वरस्य पूजनम् यद्यद् वयं कुर्मः तत् लोकसङ्ग्रहार्थं कुर्मः यद्यद्वयं कुर्मः यदा वयं लोकसङ्ग्रहार्थं कुर्मः लोक एव विश्वात्मा विश्वभावनः स एव खलु अतः अस्माकं सर्वे जनाः यदि स्वकर्माणि कुर्वन्ति चेत् तदा एव ईश्वरस्य प्रीतिः भवति परमेश्वरप्रीत्यर्थम् इति वदामः वयं सर्वदा एवं परमेश्वरप्रीत्या किं भवति चित्तशुद्धिः भवति अस्माकं चित्तशुद्धिद्वारा किं भवति ज्ञाननिष्ठा योग्यता भवति ज्ञाननिष्ठा इति कक्षायां प्रवेष्टुम् अस्माकं योग्यता भवति इति अत्र विषयः तदेव वयं सर्वदा प्रतिदिनं कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणाय इति समर्पयामि नारायणाय समर्पयामि इति वदामः नारायण इत्युक्ते परं ब्रह्म
तत्र ईश्वरः एव अत्र स्वीकरणीयः। नारायणाय इति समर्पयामि इति वयं वदामः खलु। एवम् अत्र अत्र अन्यः विशेषः अपि अत्र रामसुखदास महाशयैः लिखितमस्ति। स्वयोग्यता अस्माकं स्वयोग्यतानुसारेण वयं कर्माणि कुर्मः चेत् रागद्वेषादयः न भवन्ति मनुष्येषु। यदि यः कश्चित् अत्यन्तं गुणवान् वर्तते, योग्यतानुसारेण तस्य स्थानं नास्ति, तस्य कर्माणि न भवन्ति इति चिन्तयन्तु। एवं भवति चेत् तस्य रागद्वेषादयः भवन्ति। अयं निकृष्टः, सः उत्तमस्थाने तिष्ठति इति भवति खलु। एवं स्वयोग्यतानुसारेण एव मनुष्याः सर्वे अपि कर्माणि कुर्वन्ति चेत् रागद्वेषार्थेषु रागद्वेषादयः न भवन्ति। स्वकर्मणि एवम् अत एव स्वकर्मणि तत्परो भूत्वा कर्माणि तत्परेण भूत्वा कर्माणि करणीयानि इति अत्र ते लिखन्ति। तदपि स्वीकर्तुं शक्नुमः। अनन्तरश्लोकं पठतु श्रीनिवास। तथैव आचार्य। श्रेयान् स्वधर्मो विगुणः। श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषम्। तदेव अत्र मुख्यतः अर्जुनम् उद्दिश्य, अर्जुनं मनसि निधाय अयं श्लोकः वर्तते। श्रेयान् स्वधर्मः विगुणः परधर्मात् इति एक एव शब्दः। परेषां धर्मः परधर्मः। परधर्मात् सुअनुष्ठितात् परधर्मात् स्वधर्मः विगुणः अपि। विगुणः अपि इति अपि शब्दः स्वीकरणीयः इति। अत्र स्वगुणं स्वधर्मः विगुणः इति कस्मात् कारणात् इत्युक्ते आनन्दगिरेः व्याख्यायां ते लिखन्ति, युद्धं कर्म वर्तते खलु, युद्धमिति करणीयम्। युद्धं कर्म हिंसात्मकम्, अहं न करिष्यामि, स्वजनान् न हनिष्यामि इति श्री अर्जुनेन उक्तं खलु। अत एव तम् उद्दिश्य अयं श्लोकः अर्जुनम् उद्दिश्य। श्रेयान् स्वधर्मः विगुणः परधर्मात् सु अनुष्ठितात् स्वभावनियतम्। एक एव शब्दः स्वभावनियतम् इत्युक्ते स्वभावेन नियतम् अथवा विहितम् अथवा व्यवस्थापितमिति। स्वभावेन व्यवस्थापितं कर्म। स्वभावेन इत्युक्ते स एव अर्थः स्वीकरणीयः। सत्त्वरजस्तमो गुणाः इति गुणानां कारणादेव इति। एवं कर्म कुर्वन् इत्युक्ते कुर्वन् न आप्नोति किल्बिषम्। किल्बिषम् इत्युक्ते पापं न प्राप्नोति। सुलभः एव श्लोकः। तत्र विगुणः, श्रेयान् स्वधर्मः विगुणः। कदाचित् स्वधर्मः विगुणः भवति। यथा मुख्यतया डैलमा इति वदामः, मारल् डैलमा इति वदामः। मारल् डैलमा यदा भवति, यथा तत्रापि ईश्वरार्पणबुद्ध्या एव स्वकर्माणि करणीयानि खलु। ईश्वरार्पणबुद्ध्या इत्युक्ते लोकसङ्ग्रहार्थमेव कर्माणि करणीयानि। उदाहरणतया कश्चित् जड्ज् न्यायाधीशः भवति इति चिन्तयन्तु। न्यायाधीशेन मरणदण्डः दातव्यः कस्मैचित्। कश्चित् अपराधी भवति, तस्मै मरणदण्डः दातव्यः। तदानीं यदि न्यायाधीशः चिन्तयति न न न टेररिस्ट् भवतु तथापि मरणदण्डनं न ददामि इति चिन्तयति चेत् सः स्वधर्मात् च्युतः एव, स्वधर्मं न निर्वर्तयति। एवमेव युद्धमपि, यत्रापि हिंसात्मकं कर्म, हिंसा वर्तते, तदानीं यदा यदि आवश्यकं भवति युद्धं करणीयमेव भवति। अर्जुनमुद्दिश्य एव अस्माभिः सर्वैरपि युद्धं करणीयमिति न अत्र सन्देशः। अस्माभिः समाजे यत् कर्म करणीयम्, अस्माकं गुणानाम् अनुसारेण, अस्माकं स्वभावानुसारेण यत् कर्म करणीयं तत् अस्माभिः करणीयमेव। परधर्मात् इत्युक्ते अत्र पुनः नीलकण्ठः अपि लिखति भिक्षाचरणात् इति। भैक्ष्यमपि इह लोके इति अर्जुनेन उक्तं खलु। श्रेयो भोक्तुं भैक्ष्यमपि इह लोके इति। गुरून् हत्वापि महानुभावान् श्रेयो भोक्तुं भैक्ष्यमपि इह लोके इति पूर्वमुक्तम्। एवमेव पापमेव आश्रयेदस्मान् हत्वा एतान् आततायिनः इति उक्तवान्। एतान् आततायिनः हत्वा, आततायी इति एकत्र वदति। आततायी इत्युक्ते अग्निदः गरदः इत्यादि वर्णनं कृतं खलु आततायी शब्दस्य। आततायिनम् आयान्तं हन्यात् झटिति हन्यात् इति अपि वाक्यं वर्तते, धर्मसूत्रं वर्तते।
तथापि अर्जुनः किं वदति? पापमेव आश्रयेदस्मान् हत्वा इतान् आततायिनः पापम् आश्रयेदस्मान् इति वदति। एवं तस्य मनसि तत्र द्वैविध्यं वर्तते, डैलमा, द्वैविध्यं वर्तते। अत एव तत् इदानीम् अपसरणीयं भवति। अत एव परधर्मात् सु अनुष्ठितात् हिंसासु शून्यमपि, किं परधर्मः हिंसाशून्यमपि अयुक्तः इति। अत्र परधर्मः इत्युक्ते किं? भिक्षाटनादिकं, भिक्षाटनं सम्यक् करोति सम्यक् करोति चेदपि, यथा ते एकचक्रपुरे कृतवन्तः, भिक्षाटनं सम्यक् करोति चेदपि तस्मात् स्वधर्मानुष्ठानमेव श्रेयान्। कस्मात् कारणात् इत्युक्ते समाजस्य उद्धरणं, न तु स्वलाभाय, समाजस्य रक्षणार्थमेव स्वकर्म सर्वधर्माणि खलु। ब्राह्मणः अपि अध्ययनम् अध्यापनं कस्मात् कारणात् उक्तम् इत्युक्ते सर्वेषु कालेषु अस्माकम् उपनिषत्सु किं वर्तते, अस्माकं ग्रन्थेषु किं वर्तते, महाभारते किं वर्तते इति अन्य सर्वेभ्यः जनेभ्यः वक्तव्यं खलु। यदि न उच्यते चेत् अस्माकं सन्दर्भानुसारेण इदानीन्तनकाले नूतनानि मीडिया आगतानि, सर्वेषां मीडिया माध्यमानामपि उपयोगः करणीयः। यदि वाट्साप् भवतु वा, किमपि अन्यत् भवतु वा, यूट्यूब् भवति वा, यत्किमपि भवतु, सर्वेषां माध्यमानाम् उपयोगः करणीयः, विषयः सर्वेभ्यः वक्तव्यः इत्येवं विषयः खलु। यदि न जानन्ति चेत् तेषां मनसि अन्यजनैः यत् उक्तं तदेव तेषां मनसि प्रविशति। अन्यजनैः किमपि असत्यकथनं भवति, असत्यकथनं, फाल्स् नेरेटिव् इति वदामः खलु, असत्यकथनं, भवन्तः सर्वेपि मूर्खाः, भवन्तः सर्वेपि एवं हिंसकाः, भवन्तः सर्वेपि एवं सर्वान् जनान् पीडितवन्तः, भवन्तः सर्वेपि पीडकाः इति वदन्ति चेत् तत् नेरेटिव् एव अस्माकं मनसि प्रविशति। महाभारते कानि के उत्तमाः विषयाः सन्ति, अस्माकं चिन्तनं कथमासीत्, उपनिषत्सु अस्माकं चिन्तनं कथं वर्तते इत्येवं वयं ज्ञातुमपि न शक्नुमः। अस्माकं बुद्धिः एव तत्र न गच्छति। अत एव अस्माकं सर्वेषां कार्यं मुख्यं कर्तव्यं किम् इत्युक्ते प्रप्रथमं पठनीयम्, अवगन्तव्यं, गुरोः सकाशात् पठनीयं भवति, एवं वक्तव्यं भवति अस्माकं बालकेभ्यः वा अन्येभ्यः वा सर्वेभ्यः वक्तव्यं भवति। परधर्मात् सु अनुष्ठितात् स्वधर्मः एव विगुणः अपि यत्किञ्चित् वैगुण्यं वर्तते अत्र युद्धे, किं वैगुण्यम् इत्युक्ते हिंसा एव भवति इति। एवं स्वभावनियतम् इत्युक्ते गुणानुसारेण स्वस्य स्वभावेन व्यवस्थापितं कर्म कुर्वन् न आप्नोति किल्बिषं, पापं न प्राप्नोति इति। अत्र शङ्कराचार्याः विषक्रिमेः उदाहरणं ददति शङ्कराचार्यः। विषक्रिमी कथं भवति? विषक्रिमिन्यायेन जीवाम्यहम् इति किमपि श्लोके वर्तते कुत्रापि। विषमेव भुङ्क्ते तत्रैव जीवति, विषमेव भुङ्क्ते तस्मिन्नेव जीवति इति विषक्रिमिन्यायः इति वदामः। एवं विषक्रिमिन्यायेन युद्धमपि यज्ञः इति स्वीकृत्य, युद्धमपि यज्ञः, अयं यज्ञः, यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः इति उक्तं खलु। यज्ञार्थात् कर्मणो चतुर्थाध्याये यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः इति, यज्ञार्थात् कर्म तृतीयाध्याये वा वर्तते। एवं युद्धमपि यज्ञः इति मत्वा, यथा यज्ञाचरणसमये चित्तशुद्धिप्राप्तये स्वधर्मानुष्ठानं वयं कुर्मः, स्वकर्मानुष्ठानम्, एवमेव अत्रापि स्वकर्मानुष्ठानम् इदानीं करणीयम् इति अत्र विषयः। इदानीं त्रयः श्लोकाः पठिताः। अत्र कश्चित् प्रश्नः वर्तते वा? धन्यवादः आचार्य। प्रश्नाः न सन्ति आचार्य। तर्हि विरमामः। हरिः ओम् तत्सत्।